सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयम् करुणालयम् नमामि भगवत्पादम् शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। दशश्लोकी प्रकरणस्य प्रथमं श्लोकं पठामः। न भूमिर्न तोयं न तेजो न वायुः न खं नेन्द्रियं वा न तेषां समूहः। अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेकोऽवशिष्टः शिवः केवलोऽहम्। प्रतिकर्म व्यवस्था तदर्थं काचित् प्रक्रिया इदानीं विचार्यते। तत्र अंतःकरणस्य त्रयो भागाः कृताः। एकः देहस्य अन्तः वर्तमानः भागः, स एव भागः कर्ता अहंकारः इति च अभिधीयते। द्वितीयः भागः देह विषय मध्यवर्ती भागः। देह विषययोः अंतराल प्रदेशे यः अंतःकरणस्य भागो वर्तते तादृशः दण्डायमानो भागः वृत्तिज्ञानम् इत्यभिधीयते। तृतीयः भागः विषयव्यापकः, विषयदेशं प्राप्य विषयाकारतां प्राप्यमाणः अंतःकरणस्य यो भागः वर्तते सः अभिव्यक्तियोग्यत्वम् इत्युच्यते। एवं अंतःकरणस्य त्रयो भागाः सन्ति। तदा तत्र अंतःकरणस्य त्रिषु भागेषु अभिव्यक्तं यत् चैतन्यं वर्तते
तच्चैतन्यम् अपि अंतःकरणभेदात् त्रिधा भवति। यद्यपि चैतन्यम् एकमेव तथापि उपाधिभेदात् त्रिधा भवति। प्रथमो भागः कर्तृभागावच्छिन्नः, नाम देहस्य अन्तः अंतःकरणस्य यो भागः वर्तते तत्र अभिव्यक्तं चैतन्यम् इत्युक्ते कर्तृभागावच्छिन्नं कर्तृभागे अभिव्यक्तं चैतन्यम्, कर्तृभागावच्छिन्नं चैतन्यम्। प्रमाता इत्युच्यते, तस्य संज्ञा प्रमाता इति। तस्य अंतःकरणभागस्य नाम कर्ता इति, तत्र अभिव्यक्तस्य चैतन्यस्य नाम वर्तते प्रमाता इति। क्रियाभागावच्छिन्नचिदंशः प्रमाणम्। अंतःकरणस्य यः भागः क्रिया इत्युक्तः, क्रिया इत्युक्ते वृत्तिज्ञानं, वृत्तिज्ञानं क्रिया इति नामद्वयं कृतं वर्तते। अंतरालप्रदेशे यः अंतःकरणस्य भागो वर्तते तस्य नाम वृत्तिज्ञानं क्रिया इति नामद्वयम्। तत्र अभिव्यक्तं चैतन्यं नाम तत्र अभिव्यक्तस्य चैतन्यस्य यः अंशः वर्तते सः प्रमाणम् इत्युच्यते। वृत्तिज्ञाने अभिव्यक्तं चैतन्यं प्रमाणम्। अपि च विषयगतः इत्युक्ते विषयप्रदेशं व्याप्य अंतःकरणस्य यो भागस्तिष्ठति तस्य नाम अभिव्यक्तियोग्यत्वम् इति सिद्धान्तिना कृतं वर्तते, ग्रन्थकृता कृतं वर्तते। तत्र यः चिदंशः अभिव्यक्तो वर्तते सः प्रमितिः इति व्यवह्रियते। प्रमितिः इति, प्रमितिः प्रमा इत्यनर्थान्तरम्। एवं अंतःकरणे अभिव्यक्तस्य नाम अंतःकरणे प्रतिबिंबितस्य चैतन्यस्य त्रयो भागाः कृताः सन्ति। त्रीणि नामानि कृतानि सन्ति। एकः प्रमाता, अपरः प्रमाणम्, तृतीयं प्रमितिः इति। एवं चेत् तत्र प्रमेयं किम्? प्रमेयम् इत्युक्ते प्रमायाः विषयः प्रमेयम् इत्युच्यते। तत् किम् इति चेत् प्रमेयं तु विषयगतं ब्रह्मचैतन्यम् एव अज्ञातम् तदेव च ज्ञातं सत्फलम्। विषयगतं यद् ब्रह्मचैतन्यम् पूर्वं यस्य चैतन्यस्य संज्ञाः कृताः तत्तु अंतःकरणे प्रतिबिंबितस्य चैतन्यस्य संज्ञाः आसन्।
किन्तु इदानीम् उच्यमानं चैतन्यं न प्रतिबिम्बितं चैतन्यं, न अंतःकरणवृत्तौ प्रतिबिम्बितं चैतन्यं, किन्तु इदं तु अधिष्ठानभूतं चैतन्यमेव। विषयगतं ब्रह्म चैतन्यम् इत्युक्ते विषयस्य अधिष्ठानभूतं यद् ब्रह्म चैतन्यं वर्तते। वेदान्तशास्त्रे सर्वं ब्रह्मणि अध्यस्तम् इति प्रतिपाद्यते। सर्वं ब्रह्मणि अध्यस्तम् इत्युक्ते सर्वस्य अधिष्ठानं ब्रह्म इत्यर्थः। यदि सर्वस्य अधिष्ठानं ब्रह्म तर्हि यद्यद् नाम वा रूपं वा वर्तते, यो यो विषयः वर्तते, तत्र सर्वत्रापि तस्य अधिष्ठानभूतं ब्रह्म चैतन्यं वर्तते। यथा कश्चन घटः अस्ति इति चेत् तस्मिन् घटे अपि घटस्य अधिष्ठानभूतं ब्रह्म चैतन्यं वर्तते। तद् ब्रह्म चैतन्यं विषयगतं ब्रह्म चैतन्यं नाम घटादिषु विषयेषु यद् ब्रह्म चैतन्यं वर्तते तदेव प्रमेयम् इत्युच्यते। कस्याश्चित् प्रमायाः प्रमेयं किम् इति चेत् वस्तुतः घटः एव प्रमेयं न भवति। प्रायः वयं वदामः घटः एव प्रमेयम् इति। यदि घटप्रमा वर्तते, घटप्रमायाः विषयः घटः इति वयं मन्यामहे प्रायः, किन्तु वेदांत प्रक्रियायां तथा नास्ति। घटः एव प्रमेयं न भवति। घटः प्रमेयं कुतो न भवति इत्यत्र हेतुरस्माभिः पूर्वमेव दृष्टः। स्मर्यते किम्? जडे अज्ञानं नास्ति। जडे अज्ञानं नास्ति इत्यतः जडः प्रमायाः विषयोऽपि भवितुं नार्हति। तस्मात् प्रमायाः यः विषयः वर्तते सः जडः न स्यात्, किन्तु जडावच्छिन्नं यत् चैतन्यं वर्तते, जडावच्छिन्नं जडस्य अधिष्ठानभूतं यत् चैतन्यं वर्तते तदेव वस्तुगत्या प्रमायाः विषयो भवति इति सिद्धान्तः। तस्मात् तं सिद्धान्तमाश्रित्य एवमुच्यते प्रमेयं तु विषयगतं ब्रह्म चैतन्यम् एव। विषयगतं यद् ब्रह्म चैतन्यं, विषय तत्र घटादि विषयः प्रमेयं न भवति। विषये यद् ब्रह्म चैतन्यं वर्तते तदेव घटादि ज्ञानस्य विषयो भवति इति प्रक्रिया। अवगम्यते खलु? विषयगतं ब्रह्म चैतन्यम् एव प्रमेयम्। विषयगतं ब्रह्म चैतन्यं प्रमेयं कदा भवति इति चेत् यदा तत् अज्ञातं तिष्ठति तदा तत् प्रमेयं भवति। अज्ञातं ब्रह्म चैतन्यं प्रमेयम् इत्युच्यते। अत्र अस्माभिः किञ्चित् अन्यत्
प्रसंगात् किंचित् अन्यत् मया स्मर्यते। वेदान्तस्य अनुबन्धचतुष्टयम् इति वयं वदामः। यदा वेदान्तस्य अनुबन्धचतुष्टयस्य विचारः प्रवर्तते तदा विषयः प्रयोजनम् इत्यस्ति। वेदान्तस्य विषयः कः, वेदान्तस्य प्रयोजनं किम् इति प्रश्नः आयाति। तदा वेदान्तस्य विषयः किं? ब्रह्म। ब्रह्म एव वेदान्तस्य विषयः। तदेव अथातो ब्रह्म जिज्ञासा इति बादरायणैः आचार्यैरुच्यते। वेदान्तस्य विषयः ब्रह्म। वेदान्तस्य प्रयोजनं किम्? वेदान्तस्य प्रयोजनम् अपि ब्रह्मैव। ब्रह्मैव प्रयोजनम्। यथा तैत्तिरीये ब्रह्मानन्दवल्यां ब्रह्मविदाप्नोति परम् इत्यस्ति। तत्र परम् इत्युक्ते किम्? आचार्याः किं वदन्ति? तद्ब्रह्मैव परम् इति। ब्रह्मविदा यत् परं प्राप्यते पुरुषार्थभूतं तदपि ब्रह्मैव इत्युक्ते वेदान्तस्य प्रयोजनम् अपि ब्रह्मैव इत्यायाति। प्रायः अन्यत्र विषयः अन्यः स्यात्, प्रयोजनम् अन्यत् स्यात्, किन्तु वेदान्ते तथा नास्ति। वेदान्ते विषयः अपि ब्रह्मैव, प्रयोजनम् अपि ब्रह्मैव। अस्माभिः प्रयोजनं मोक्षः इत्युच्यते, किन्तु मोक्षः परमानन्दः इति यत् प्रयोजनम् उच्यते तत् किं? तत्तु ब्रह्मणः स्वरूपमेव इत्यतः प्रयोजनम् अपि ब्रह्मैव भवति। एवं चेत् तत्र कश्चन भेदः अपेक्षते खलु। विषयः अपि ब्रह्मैव, प्रयोजनम् अपि ब्रह्मैव इत्युक्ते तत्र कश्चन भेदः अपेक्षितो भवति। कथं ब्रह्म विषयः अपि भवितुमर्हति, प्रयोजनम् अपि भवितुमर्हति इति वक्तव्यं भवति। तदा अस्माभिरुच्यते तदेव ब्रह्म अज्ञातं सत् वेदान्तस्य विषयो भवति। अज्ञातं ब्रह्म वेदान्तस्य विषयो भवति। तदेव ज्ञातं सत् वेदान्तस्य प्रयोजनं भवति इत्यस्माभिरुच्यते। नाम वेदान्तस्य, वेदान्तप्रमाणस्य विषयः प्रयोजनं च ब्रह्म एव इति। तदेवानुसृत्य इह उच्यते, अस्यां प्रक्रियायामप्येवमेव उच्यते, न केवलं वेदान्तस्य अपितु सर्वस्यापि प्रमाणस्य, सर्वस्याः अपि प्रमायाः विषयः प्रमेयं किम् इति चेत् अज्ञातं ब्रह्मचैतन्यम् एव विषयः। वस्तुगत्या ब्रह्मचैतन्यम् एव प्रमाणस्य विषयो भवितुमर्हति। ब्रह्मचैतन्यं विहाय किञ्चिदन्यत् अज्ञानस्य विषयो न भवितुमर्हति, न प्रमायाः विषयो न भवितुमर्हति इत्येतदस्माभिः दृष्टमेव। तत्र भूयोऽपि न वक्तव्यमिति मन्ये। तस्मात् तदेवाश्रित्य उच्यते सर्वस्याः अपि प्रमायाः विषयः अज्ञातं ब्रह्मचैतन्यम् एव इति। इदानीं ब्रह्मज्ञानस्य तु ब्रह्म एव विषयो भवति इति ज्ञातुं शक्यते,
किन्तु घटप्रमायाः अपि ब्रह्मचैतन्यमेव कथं विषयः इत्येतत् पृच्छ्यते चेत् तत्र अवगन्तव्यं तत्र घटावच्छिन्नं यद् ब्रह्मचैतन्यं वर्तते घटप्रमायाः विषयः घटावच्छिन्नं ब्रह्मचैतन्यं तत्र घटः अवच्छेदकत्वेन अस्माभिः स्वीक्रियते न तु विषयत्वेन विषयः चैतन्यमेव प्रमेयं चैतन्यमेव इत्येतद् पूर्वमेव दृष्टमस्माभिः इदानीं मया केवलं स्मार्यते तदेव च ज्ञातं सत्फलं तदेव ब्रह्मचैतन्यं प्रमायाः फलम् अपि भवति फलं नाम प्रमायाः फलम् इत्युक्ते आवरणनिवृत्तिरेव प्रमायाः फलं भवति तदेव च ब्रह्मचैतन्यं ज्ञातम् इत्युक्ते अभिव्यक्तं निवृत्तावरणम् इति यावत् ज्ञातम् इत्युक्ते अत्र अभिव्यक्तम् इत्यर्थः निवृत्तावरणं सत् यदा ब्रह्मचैतन्यस्य घटावच्छेदेन तस्य आवरणं निवर्तते अज्ञानावरणं निवर्तते तदा तदेव ब्रह्मचैतन्यं फलं भवति वृत्त्या आवरणे निवृत्ते ब्रह्मणा एव स्वतःस्फूर्तिमता घटादेः स्फूर्तिसंभवात् तदर्थं घटाकारवृत्तौ प्रतिबिम्बकल्पनम् अप्रामाणिकमिति भावः एतत्तु इदानीं न विचार्यते एतावदवगम्यते चेत् पर्याप्तम् प्रमायाः फलम् अपि ब्रह्मचैतन्यम् एव फलम् इत्युक्ते केनचित् प्रमाणेन कयाचित् प्रमया किम् अभिव्यज्यते तदेव तस्य फलं भवति प्रमाणेन यद् अभिव्यक्तं भवति यस्य आवरणं निवृत्तं भवति तदेव तस्य फलम् इत्युच्यते एवं एतावत्पर्यन्तं विभागः कृतः कीदृशं चैतन्यं प्रमाणम् इत्युच्यते कीदृशं चैतन्यं प्रमाता इत्युच्यते इत्येतदुक्तम् इदानीं प्रतिकर्मव्यवस्था इममेव विभागम् आश्रित्य प्रतिकर्मव्यवस्था उच्यते अत्र च यस्मिन् पक्षे अंतःकरणावच्छिन्नो जीवः यस्मिंश्च पक्षे सर्वगतः असंगः अविद्याप्रतिबिम्बो जीवः तत्र उभयत्रापि प्रमात्रचैतन्योपरागार्थ विषयगतचैतन्यावरणभंगार्थ च अंतःकरणवृत्तिः इदानीम् अंतःकरणवृत्तेः किं प्रयोजनम् इत्येतदुच्यते अंतःकरणवृत्तेः प्रयोजनसिद्ध्यर्थम् एव प्रतिकर्मव्यवस्था अपेक्षिता भवति एतदेव पूर्वमस्माभिः उक्तमासीत् दृष्टमासीत् यदि
चैतन्यं सर्वत्र वर्तते तर्हि सर्वैः सर्वे विषयाः सदा ज्ञायेर, किन्तु तथा न भवति। केनचित् कदाचित् किंचित् कश्चिदेव विषयः ज्ञायते, तत्रापि ज्ञानार्थम् इन्द्रियाणाम् अपेक्षा वर्तते, अंतःकरणस्य वृत्तेरपेक्षा वर्तते। एतत् सर्वं कथम् उपपाद्यते वेदान्तशास्त्रे इत्यस्य चोद्यस्य समाधानार्थं प्रतिकर्म व्यवस्था अपेक्षते। तत्र उच्यते अत्र अत्र इत्युक्ते प्रमात्रादिमध्ये प्रमात्रादिषु यस्मिन् पक्षे अत्र प्रतिकर्म व्यवस्था अपि पक्षभेदेन उपपादनीया भवति। अत्र प्रायः विभागद्वयम् एव अस्माभिः करणीयं भवति। एकः अन्ये सर्वे वेदान्तिनः इत्युक्ते विवरणानुयायिनः वार्तिकानुयायिनः एते सर्वेपि मिलित्वा एकः पक्षो भवति। वाचस्पतिमिश्राणां तु अन्यः पक्षः। वाचस्पतिमिश्राणां पक्षं विहाय अन्येषां सर्वेषां मते एवमेव भवति। तदेव उच्यते यस्मिन् पक्षे इत्युक्ते वाचस्पतिमिश्राणां पक्षं विहाय अन्यस्मिन् पक्षे अंतःकरणावच्छिन्नो जीवः, तत्रापि प्रक्रियाभेदः वर्तते। केषाञ्चिन्मते जीवः इत्युक्ते अंतःकरणावच्छिन्नो जीवः, केषाञ्चिन्मये यस्मिंश्च पक्षे सर्वगतः असंगः अविद्याप्रतिबिम्बो जीवः, केषाञ्चिदन्येषां पक्षे जीवः नाम अविद्याप्रतिबिम्बः, नाम अविद्यायां चैतन्यस्य यत् प्रत्यः प्रतिबिम्बो वर्तते सः जीवः इति केषाञ्चित् पक्षः। तत्र पक्षद्वयम् इत्युक्ते अस्माभिः आभासवादः प्रतिबिम्बवादः इति न स्वीक्रियते। केषाञ्चित् आभासवादिनाम् एव मते एवं पक्षः स्यात्। कीदृशः पक्षः? अविद्यायां प्रतिबिम्बितं चैतन्यं जीवः इति एकः पक्षः। अपरः पक्षः अंतःकरणे प्रतिबिम्बितं चैतन्यं जीवः इति। एवं पक्षद्वयं वर्तते। एतौ द्वौ पक्षौ आभासवादरीत्या अपि भवतः, प्रतिबिम्बवादरीत्या अपि भवतः। नाम तत्र आभासप्रतिबिम्बवादस्य भेदः नास्ति। अत्र अयं भेदः अन्यः भेदः। केषाञ्चिन्मये अंतःकरणावच्छिन्नं चैतन्यं जीवः, केषाञ्चिन्मये अविद्याप्रतिबिम्बितं चैतन्यं जीवः इति। अंतःकरणावच्छिन्नो जीवः, यदि जीवः अंतःकरणावच्छिन्नो भवति तर्हि जीवः सर्वगतो न भवति। अस्मिन् पक्षे जीवः सर्वगतः इति न स्वीकर्तुं शक्यते। जीवः अंतःकरणे एव तिष्ठति, अंतःकरणात् बहिः जीवः नास्ति इत्ययं पक्षः। किन्तु अपरः पक्षः अविद्याप्रतिबिम्बः जीवः इति। अविद्याप्रतिबिम्बः इत्युक्ते अविद्यायां यः यत् चैतन्यं प्रतिबिम्बितं वर्तते सः जीवः इति अपरः पक्षः। यस्मिंश्च पक्षे नाम अपरे पक्षे सर्वगतः इत्युक्ते
अविद्या सर्वत्र वर्तते। अस्माभिः अविद्या सर्वगता इति स्वीक्रियते। सर्वगता इत्युक्ते सृष्टौ सर्वत्र वर्तते, सर्वेषु विषयेषु अविद्या व्याप्य तिष्ठति। अंतःकरणम् अवच्छिन्नम् अल्पपरिमाणं वर्तते, किन्तु अविद्या सर्वत्र वर्तते, सर्वेषु विषयेषु वर्तते। अविद्या अंतःकरणावच्छिन्नं न भवति, अविद्या तु सर्वत्र वर्तते इत्येव स्वीक्रियते। यस्मिंश्च पक्षे यदि अविद्या सर्वत्र वर्तते इत्युक्ते सर्वं विषयं व्याप्य तिष्ठति, प्रपंचं व्याप्य तिष्ठति इत्यभिप्रायः। यदि अविद्या प्रपंचं व्याप्य तिष्ठति तर्हि तस्मिन् प्रतिबिम्बितं यत् चैतन्यं तदपि सर्वगतं स्यात्। नाम यदि उपाधिः सर्वगतं भवति, उपाधिः सर्वगतो भवति, तर्हि उपाधौ प्रतिबिम्बितं चैतन्यम् अपि सर्वगतं स्यात्। तस्मात् सर्वगतः येषां नये जीवः अविद्या प्रतिबिम्बः तत्र जीवः सर्वगतः इति स्वीक्रियते। किन्तु असंगः, यद्यपि जीवः सर्वगतः तथापि जीवः असंगः। अत्र असंगः इत्यस्य अभिप्रायः घटादि तादात्म्य शून्यः इत्यर्थः। नाम कारणं कार्ये, कारणस्य कार्ये तादात्म्यं भवेत्। अस्मिन् पक्षे जगतः कारणभूतं चैतन्यम् अन्यत्, नाम ईश्वर चैतन्यं जगतः कारणभूतं भवति, किन्तु जीव चैतन्यं, जीवः जगतः कारणं न भवति। जगतः सृष्टिः जीवात् न भवति, तत्तु ईश्वरात् भवति। यस्मात् सृष्टिः ईश्वरात् भवति तस्मात् ईश्वरः सर्वेषु विषयेषु वर्तते, सर्वेषु विषयेषु ईश्वरस्य तादात्म्यं वर्तते, ईश्वर चैतन्यस्य तादात्म्यं वर्तते, किन्तु जीव चैतन्यस्य तादात्म्यं विषयेषु नास्ति। कुतः नास्ति इति चेत् जीव चैतन्यं जगतः उपादानं नास्ति, ईश्वर चैतन्यं जगतः उपादानं वर्तते। उपादानस्य कार्येषु तादात्म्यं भवेत्, किन्तु जीवचैतन्यस्य कार्येषु तादात्म्यं नास्ति। इत्यतः घटादि तादात्म्य शून्यः इति असंगः इत्यस्य अभिप्रायः। जीवान्यचितः एव जगदुपादानत्वात् जीवस्य घटादि तादात्म्य शून्यता इति भावः। नाम अस्मिन् पक्षे ईश्वरः इत्युक्ते जीवान्यचित्, जीवात् भिन्नं यत् चैतन्यं वर्तते तस्यैव जगदुपादानता अस्ति। तस्मात् जीवः घटादि तादात्म्य शून्यः, अयमेव असंगः इत्यस्य अभिप्रायः। यद्यपि जीवचैतन्यं सर्वगतं वर्तते तथापि तस्य स्वतः कार्यैः सह संबंधः नास्ति इत्यभिप्रायः। तत्र नाम अस्मिन् पक्षे
अस्मिन्नेव एकस्मिन्नेव पक्षे जीवस्य प्रक्रिया द्विविधा वर्तते, किन्तु अयम् एकः एव पक्षः इति प्रतिकर्म व्यवस्था दृष्ट्या अयम् एकः एव पक्षः इति चिन्तयितुं शक्यते। यद्यपि जीवः कः इत्यत्र अनयोः भेदः अस्ति, तथापि प्रतिकर्म व्यवस्था दृष्ट्या एकः एव पक्षो भवति। तत्र उभयत्रापि नाम अनयोः द्वयोः अपि पक्षयोः प्रमात्रचैतन्योपरागार्थ विषयगतचैतन्यावरणभङ्गार्थ च अंतःकरणवृत्तिः, उभयोः पक्षयोः अंतःकरणवृत्तिः। किमर्थम्? अंतःकरणवृत्तेः प्रयोजनं किं भवति, तस्य कार्यं किं भवति इत्येतदुच्यते। तस्य कार्यद्वयं वर्तते। अंतःकरणवृत्तेः एकं कार्यं भवति प्रमात्रचैतन्योपरागार्थ। अस्मिन् पक्षे जीवः इत्युक्ते प्रमात्रचैतन्यं भवति। प्रमात्रचैतन्यं जीवः इत्युच्यते। अंतःकरणे प्रतिबिम्बितम्, अंतःकरणे वर्तमानं यत् चैतन्यम्, अंतःकरणसम्बद्धं यत् चैतन्यं वर्तते, अंतःकरणे प्रतिबिम्बितं, तदेव प्रमाता इत्युच्यते। अनयोः पक्षयोः जीवस्य विषयेण सह सम्बन्धः नास्ति। जीवः अन्यः, विषयः अन्यः। यदि अस्माभिः अंतःकरणावच्छिन्नः जीवः इति स्वीक्रियते, तर्हि जीवः अत्रैव अस्ति, अंतःकरणप्रदेशे एव अस्ति। घटः बहिरस्ति, बहिर्वर्तमानः घटः तस्य प्रमात्रा सह तस्य पूर्वमेव सम्बन्धः नास्ति। तयोः देशौ भिन्नौ वर्तेते, तस्मात् घटस्य विषयस्य प्रमातुः जीवस्य च सम्बन्धः न भवति। यदि जीवेन घटः ज्ञातव्यः, तर्हि जीवस्य घटस्य च नाम प्रमातुः घटस्य च सम्बन्धः अपेक्षितो भवति। सः सम्बन्धः कथं सिद्ध्यति इति चेत् वृत्तिद्वारा सिद्ध्यति। इदानीं तत्र घटे अपि चैतन्यं वर्तते, घटे अपि चैतन्यम् अस्ति। किं चैतन्यं? घटस्य अधिष्ठानभूतं ब्रह्मचैतन्यं, तत्तु घटे अपि अस्ति, घटप्रदेशे अप्यस्ति। तेनैव चैतन्येन घटस्य स्फुरणं भविष्यति खलु। घटप्रदेशे यद् ब्रह्मचैतन्यं वर्तते, घटस्य अधिष्ठानभूतं ब्रह्मचैतन्यं, तेनैव चैतन्येन घटस्य स्फुरणं भवितुमर्हति। किन्तु यद्यपि तेन चैतन्येन घटः प्रकाश्यते, तथापि तस्य चैतन्यस्य प्रमातुः च कोऽपि सम्बन्धः नास्ति। तच्चैतन्यम् अन्यत्र देशे अस्ति, प्रमाता अत्र तिष्ठति, अस्मिन् शरीरदेशे तिष्ठति। तस्मात् तस्य चैतन्यस्य घटप्रदेशे यत् ब्रह्मचैतन्यं वर्तते, तस्य मम प्रमातुश्च सम्बन्धः स्थापनीयो भवति। सः सम्बन्धः कथं सम्पाद्यते इति चेत्, सः सम्बन्धः वृत्तिद्वारा सम्पाद्यते। यदा मम प्रमातुः अंतःकरणात्
काचन वृत्तिः बहिर्गच्छति गत्वा घटदेशं व्याप्नोति तदा घटदेशे यद् ब्रह्मचैतन्यम् अस्ति तस्य ब्रह्मचैतन्यस्य मम प्रमातुश्च सम्बन्धः सिद्धो भवति। तदा तत्र ब्रह्मचैतन्यस्य यः प्रकाशः अस्ति घटं प्रकाशयति तस्य मम च सम्बन्धः जातः। तदा अहं वक्तुं शक्नोमि घटो ज्ञातः इति। वस्तुगत्या घटः पूर्वमेव ज्ञातः अस्ति, नाम तत्र वर्तमानेन चैतन्येन पूर्वमेव घटः प्रकाशितो वर्तते। घटः अप्रकाशितः नास्ति, ब्रह्मचैतन्येन पूर्वमेव प्रकाशितो वर्तते, किन्तु मम तेन सह सम्बन्धो न जातः। मम सम्बन्धः कदा यदा जायते तदैव मम अनुभवो भवति, मया घटः ज्ञातः इति। इत्युक्ते अत्र किम् अवधेयम् इति चेत् तत्र वृत्तेः अपेक्षा, प्रमातुः वृत्तेः अपेक्षा विषयस्य प्रकाशने नास्ति। विषयः तु पूर्वमेव प्रकाशमानः एव अस्ति, किन्तु तस्य विषयस्य प्रमातुश्च सम्बन्धः सम्पादनीयो वर्तते। सः सम्बन्धः वृत्त्या सम्पाद्यते इत्यभिप्रायः। किञ्चित् विचार्यते चेत् अवगन्तुं शक्यते। प्रमातृचैतन्योपरागार्था, प्रमातृचैतन्यस्य उपरागार्थ, उपरागः इत्युक्ते विषयेण सह सम्बन्धः, उपरागः इत्युक्ते स्पर्शः सम्बन्धः इत्यर्थः। तदर्था अन्तःकरणवृत्तिरपेक्षते। अपि च तस्य अन्यत् अपि प्रयोजनं वर्तते। वृत्तेः विषयगतचैतन्यावरणभङ्गार्था च। विषयगतं यत् चैतन्यं वर्तते, यथा घटप्रदेशे ब्रह्मचैतन्यम् अस्ति, किन्तु तस्मिन् ब्रह्मचैतन्ये आवरणं वर्तते। तद् ब्रह्मचैतन्यं, घटप्रदेशे यद् ब्रह्मचैतन्यम् अस्ति तत् अज्ञानेन आवृतं तिष्ठति। यदा तत् चैतन्यम् अज्ञानेन आवृतं भवति तदा अस्माभिः घटो नास्ति, घटः न भाति इति व्यवहारः क्रियते। तस्य आवरणस्य भङ्गार्थम् अपि अन्तःकरणवृत्तिरपेक्षते। इदम् अन्तःकरणवृत्तेः अपरं प्रयोजनं विषयगतचैतन्यावरणभङ्गार्था। विषयगतं यद् ब्रह्मचैतन्यं तस्य यत् आवरणम्, अज्ञानकृतम् आवरणम्, आवरणम् इत्युक्ते तत्र यत् अज्ञानं चैतन्यं नास्ति न भाति इति व्यवहारं सम्पादयति। नास्ति न भाति इति व्यवहारोत्पादकं यत् अज्ञानं वर्तते, अज्ञानस्य कार्यं वर्तते, तदेव आवरणम् इत्युच्यते।
वर्तमानः भासमानः विषयः नास्ति न भाति इति प्रतीयते, तत् केन सम्पाद्यते इति चेत् अज्ञानेन क्रियते। नास्ति न भाति इति व्यवहारः व्यवहारापादकम् अज्ञानं भवति, तदेव आवरणम् इत्युच्यते। पंचदश्याः सप्तमे प्रकरणे भवद्भिः अधीतमिति मन्ये तत्र असत्त्वावरणम् अभानावरणम् इति द्विविधम् आवरणं प्रदर्शितं वर्तते। तत्तु आत्मविषये प्रदर्शितं, किन्तु तथैव विषयगत ब्रह्मचैतन्ये चैतन्यविषयकम् अपि आवरणं भवति। तस्य विषयगत चैतन्य आवरणस्य भंगः अपेक्षते। यदा आवरणभंगो भवति तदैव तत्र विषयगतं चैतन्यं प्रकाशते। प्रकाशते इत्युक्ते स्वतः प्रकाशमानं तिष्ठति, किन्तु जीवस्य कृते तस्य प्रकाशनं तदैव भवति। अन्यथा जीवः नास्ति न भाति इति चिन्तयति। प्रथमे पक्षे इत्युक्ते तत्र पक्षद्वयं वर्तते। उभयोरपि पक्षयोः अन्तःकरणवृत्तेः इदमेव प्रयोजनं। तत्र प्रयोजनद्वयं वर्तते। चिदुपरागः जीवचैतन्यस्य विषयेण सह सम्बन्धः, अपि च आवरणभङ्गः इति प्रयोजनद्वयं वर्तते। तदर्थम् अन्तःकरणवृत्तिरपेक्षिता। इदानीम् अन्यः पक्षः वाचस्पतिमिश्राणां पक्षः। तत्र वृत्तेः किं प्रयोजनम् इत्युच्यते। यस्मिंश्च पक्षे अविद्यावच्छिन्नः सर्वगतो जीवः आवृतः। वाचस्पतिमिश्राणां पक्षः अस्माभिः स्मर्तव्यः। वाचस्पतिमिश्राणां मते अविद्या एव जीवः एव जगतः उपादानम् इत्युच्यते। अन्येषु पक्षेषु ईश्वरः जगदुपादानम्, किन्तु वाचस्पतिमिश्राणां नये जीवः एव जगतः उपादानम्। अस्माभिः दृष्टं पूर्वम्, अविद्या जीवाश्रिता अस्ति इति तेषां नयः। अविद्या जीवाश्रिता भवति, तस्मात् जीवः एव जगतः उपादानम् इति। यस्मिंश्च पक्षे इत्युक्ते वाचस्पतिमिश्राणां पक्षे अविद्यावच्छिन्नः सर्वगतो जीवः आवृतः। अस्मिन् पक्षे जीवः अविद्यावच्छिन्नः। अविद्यावच्छिन्नं चैतन्यं जीवः, अविद्योपहितं चैतन्यं जीवः इत्युच्यते। अयं जीवः सर्वगतः अस्ति। कथं सर्वगतः इत्युक्ते जीवः एव जगतः उपादानम्। जगतः उपादानभूतः अयं जीवः उपादानत्वात् सर्वेषु कार्येषु जीवस्य तादात्म्यं वर्तते। नाम उपादानस्य सर्वेषु कार्येषु तादात्म्यं वर्तते। यथा यथा मृदः तादात्म्यं सर्वेष्वपि घटेषु वर्तते, तथैव उपादानभूतस्य जगत्कारणभूतस्य जीवस्य तादात्म्यं सर्वेष्वपि विषयेषु वर्तते। इत्युक्ते जीवः सर्वगतः, न केवलं सर्वगतः, पूर्ववत् असंगोऽपि नास्ति।
यथा पूर्वमुक्तम् आसीत् सर्वगतो असङ्गः अविद्या प्रतिबिम्बो जीवः इति। तस्मिन् पक्षे जीवः यद्यपि सर्वगतः तथापि असङ्गः, किन्तु वाचस्पतिमिश्राणामन्वये जीवः असङ्गः न भवति। नाम जीवस्य तादात्म्यं विषयेषु वर्तते। जीवचैतन्यं सर्वत्र वर्तमानं सत् सर्वमपि विषयं सर्वदा भासयन्नपि तिष्ठति। पूर्वस्मिन् पक्षे किं दृष्टं, ब्रह्मचैतन्यं जगद्भासयति, किन्तु अस्मिन् पक्षे जीवचैतन्यम् एव सर्वं भासयति। ब्रह्मचैतन्यं न भासयति, जीवचैतन्यमेव भासयति। किन्तु सः आवृतस्तिष्ठति। यद्यपि स्वरूपतो भासयति तथापि आवृतः तिष्ठति इति प्रक्रिया वर्तते। तस्मिन् पक्षे जीवस्य एव जगदुपादानत्वेन जीवः एव जगतः उपादानकारणम्। तस्मात् जीवः सर्वसम्बद्धो वर्तते। सर्वसम्बद्धत्वात् जीवस्य सम्बन्धः सर्वेष्वपि विषयेषु वर्तते। तस्मात् अस्मिन् पक्षे चिदुपरागः न अपेक्षितः। चैतन्यस्य विषयेण सह प्रमातुः विषयेण सह उपरागार्थं वृत्तिर्न अपेक्षिता भवति। उपरागस्तु पूर्वमेव वर्तते। पूर्वस्मिन् पक्षे प्रमातुः विषयेण सह उपरागार्थं सम्बन्धार्थं वृत्तिरपेक्षिता, किन्तु अस्मिन् पक्षे जीवचैतन्यस्य सम्बन्धः पूर्वमेव अस्ति। प्रमातुः विषयेण सह सम्बन्धः अस्मिन् पक्षे पूर्वमेव अस्ति, किन्तु वृत्तेरपेक्षा कुतः इति चेत् आवरणभङ्गार्था वृत्तिः। आवरणभङ्गार्था एव वृत्तिर्भवति। वृत्तेरपेक्षा तत्रैव अस्ति। चिदुपरागार्थं प्रमातुः उपरागार्थं वृत्तिर्न अपेक्षिता, किन्तु वृत्तेः एकमेव प्रयोजनं, तत् आवरणभङ्गः इति विवेकः। एवं प्रक्रियाभेदेन वृत्तेः किं प्रयोजनम् इति ज्ञातव्यम्। अत्र तु संक्षेपेण उक्तो वर्तते। प्रक्रियाः संक्षेपेण उक्ताः सन्ति, अन्यत्र विस्तरेण क्वचित् प्रतिपाद्यन्ते। वाचस्पतिमिश्राणां मते वृत्तेः किं प्रयोजनम्, अन्यत्र वृत्तेः किं प्रयोजनम् इत्येतत् सर्वम् अत्र किञ्चित् संक्षेपेणैव आचार्यैर्विचारितमिदम्। अग्रे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरि